गणपतये नम भरभर सर्वजन शुवाहाईं श्री श्री आत्ण्य नो नम शिवाय ओम गोम ऊं श्री गुरभ्यो नमगलुगोपाल दत्त्रेय स्वामी न ओं श्याम झम ऐम त्रम ओम नम शिवाय वेण दत्त्रत्रत्रत्रत्रत्रत्रत्रे नम ओं द्रौ भ्रृ श्री वेण दत्तलक्ष्मीदेव ओं ह्रीं रूं ह्रीं विष्णुशक्त नमः कमलाल श्रीमेरुचक्रमा नम ओं श्रीमात्रे नम ओं जी मुहुतांबो नम ओं नमो नारायणा ओं श्रीमहा नम ओं श्रीहरिनाष्ट श्रीहरिनानाष्ट

మధుసూదనా పా దామోదర నవనికేతనావ పేంబరాబరణ భూషిత భూమి పాలా జిగ్గే జీత మధురాక్ష

पठति नित्यमनन्यचेता विष्णोः परं पदमुपैति पुनर्जा पुनर्नजातु मातु पयोदरसं इति स स्वामि ब्रह्मानन्दविरचितं हरिनामाष्टकं सम्पूर्णम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय श्रीकमलापत्यष्टकम् भुजगतल्पगतं गणसुन्दरम् गरुडवाघनमम्बुजलोचनं भुजगतल्पगतं गणसुन्दरं गरुडवाघनमम्बुजालोचनं नलिनचक्रगदाकरमव्ययम् भजत रे मनुजा अलि कुलासित कोमला कुंतलम विमल्ल पीतज कूल अमोगरं जलजि भजत रे मनुजा कमलापतिं तिमज पयचत पो

बजत रे मनुज कमल आपतिं गवनिताना कृथो न वोधरो नहि पिता जननी न च बांधवाः ब्रजति सातम मन्देन जनेन वै बजत रे मनुज कमल आपतिं सकलं सचरा चरम यतदिदं सुतरां दनयववनम

ज व्रजति विष्णुप नोध्रुव स स्वामी ब्रह्मानंद विरचित श्री कमला कमलापत्यकूर्ण ओम नमो नारायणयन ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो

रजेंद्र रघ्षात्स्ताम भवंत्म् राधयि बाधं विषय beğ खृृृृ्ष्ताह। अपारवे ज्यान दयानु भावा मतंसतामस्तभुयं प्रफद्ये। पजेकशेषव क्वेषो आम्चेषो आमाख्य। सेषो आमा

भीतिहेतोरनुवर्तनीयं नादत्वदन्यं न विभावयामि भयं कुतः स्वात्पयि सानुकन्ते रक्षा कुतः स्वास्यात् त्वयि जात रोषे खजेतन्त्रं कमलासहाया मां प्रवृत्ते स्वयि प्रवृत्ते मम किं प्रयासै स्वय प्रवृत्ते मम किं प्रयासै समाधिभङ्गेष्वपि सम्पतत्थो शरण्यभूते त्वयि भद्रकक्ष्ये अपत्रदेशोढु किञ्चनोऽहं पतनञ्च नाधाम्

शरणागततन्त्राणपराद्विगुणा बाहुना हरिणा वेङ्कटेशीयास्तु कवितार्तिकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तधुरवे नमः इति श्रीवेदान्तदेशितकृतं श्री सम्पूर्णम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय श्रीभद्रीनादाष्टकं भूवैकुण्ठकृतावासं देवदेवं जगत्पतिम् चतुर्वर्गप्रदातारं श्रीभद्रीशं नमांजत्रयहरं साक्षात् शान्ति प्रदम् परमानन्ददातारं श्रीभद्रीशं नमांज सद्यः पापक्षयकरं सद्यः कैवल्यदायकं लोकत्रयविधातारं श्रीभद्रीशं नमाम्यकम् भक्तवं च कल्पतरुं करुणारसविग्रहं भवाब्धिपारं श्रीवद्रीचन्दवां यदेवनुतं जस्वत् सर्वं लीलयोपातवशं श्रीवद्रीचन्द्रमां यनाधिनिधनं कालकालं भीमयमच्युतम् सर्वाश्चर्यमयं देवं श्रीभद्रीचं नमां यगं गन्धमादनकूटस्थं नरनारायणात्मकं बदरीकण्डमध्यस्थं श्रीभद्रीचं नमां यगं शत्रुदाधीन शत्रुदाशत्रुदासीनमित्राणाम्

य ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो um नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय हिग्रीवाष्टकम् भयाननं हयग्रीवं भारनुपुरशोभितम् पीताम्बरधरं देवं हयग्रीवमुपास्महे कुन्देन्दु शङ्कधवलं पद्मपत्रनिभीक्षणं शङ्कचक्रधरं देवं हयग्रीवमुपस्महे युक्तं नेवि कोटिसमप्रभुं रत्नकुण्डलकेयोरं भयग्रीवमुपात्महे शेषास शेषासन समासीनं लक्ष्मीनीला समन्वृतं जीवत्तकौस्तुभदरं भयग्रीवमुपात्महे योगासनसमासीनं वेदशास्त्रसमन्वितं हयग्रीवमुपात्महे हेतबन्दं चतुर्बाहुं वैजयन्ती विराजितं सर्वाभरणसंयुक्तं हयग्रीवमुपात्महे मणिपीठसमासीनं मकुटोज्ज्वलमण्डितम् मुक्ताधारधरम देवं घये क्रीम मुपात्मये ब्रह्मांड कोटिगत बस्तम अंबटा सत्रुसोमितम सर्वविद्या प्रदम देवं घये क्रीम मुपात्मये घये क्रीवास्तकं पुन्यं आयुर्वृद्धे बलं धैर्यं विद्या बुद्धे आप्नयुः सकलां कामान् सर्वत्र विजयं शुभं सर्वपापप्रशमनं हयग्रीवप्रभावतः इति हयग्रीवाष्टकं सम्पूर्णम् ॐ नमो नारायणाय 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 ॐ नमो नारायणाय

नम पर जिजल गुन्कुटा चेशवाया सूक्ष्म नमो नम नम पंकजना नमो हिण्यगर्भाया जगत कारणात्मे अच्ताय नमो नितताय नमो नमः नमो माया नमो माया भट्छन्न जगद्दात्रे महात्मने संसारसागरोत्तरज्ञानतपो ज्ञानपो ज्ञानपो ज्ञानतपो ज्ञानपोतप्रदायिने अकुण्ठमतये दात्रे, ज्ञान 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 दात्रे स्वर्गसर्गस्थित्यन्तकारिणे यदा हि वासुदेवेति प्रोक्तं पादकनाशनं तथा विलय दैतोऽयं मेघवाहनः यदा न विष्णुभक्तेषु पापं नाप्नोति संस्थितं तदा विनाशमायातु दैतोऽयं पापकर्म स्मृतमात्रो यथा सर्वं पापं व्यपोहति तदा प्रणाश मध्ये तो दैत्यो यम वेग वाहनः भवन्तु वद्राणी समस्त दोषाः प्रयान्तु नाचम जगतो किलाक्य अभेत्य भक्त्या परवेश्यरस्य मुते जगददात विमाहु देहि यस्तं पूजयते भक्त्या

లోకా సమస్తా ఈ విష్ణు అష్టకాలం వింటూ ఉన్నట్టయితే ఆయురారోగ్య అభివృద్ధి కలుగుతుంది ఉదయం మధ్యాహ్నం సాయంత్రం వింటూ ఉండండి సర్వకార్య దిగ్విజయం కలుగుతుంది సర్వ మంగళాలు కలుగుతాయి మీ ఏళ్లలో